विद्यारम्भे प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नतस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभिसिद्ध्यात् सिद्ध्यर्थं पूजितो या सुरासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वाधिसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ते साममङ्गलां हे हस्तो भगवान् मङ्गलाय तनो हरि। तदेव लग्नं सुदिनां तदेव ताराबलं च द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते विघ्नस्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजया एषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। ईश्वरे सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजम नित्यं व्रजामिं शरणं हरिम्। सर्वेष्वारम्भकारेषु त्र्यस्ते भुवनेश्वरा देवादिसन्तना सिद्धिं ब्रह्मेशान जनार्दना। विश्वेशं माधवं दुण्डिं दुण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभां निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरा सरस्वतीं प्रणम्यादो धर्मकामार्थ सिद्धये इष्टकामार्थ सिद्धये सिद्ध श्रीमन्महागणाधिपतये नमः। अथ संकल्पः। 65। कब है बेटी? इधर आओ। हाथ में आप लीजिए जोगेंद्र भैया, राइट हैंड में लीजिए, राइट हैंड में। भाभी लगाएंगे। अरे, राइट हैंड ऊपर। नीचे, राइट हैंड ऊपर। ये रोज इधर, ये क्या एक्सपीरियंस है यार? रोज पूजा ही कर रहे हो यार, हाँ? चलिए। जरा इधर देखना है। सभी लोग हाथ में कुछ रख लें और 3 बार बोले ओम श्री विष्णु श्री विष्णु श्री विष्णु हरि ओम। विष्णु विष्णु विष्णु।